विलोलपिञ्छञ्चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तताः. विलोलपिञ्छम् is a compound word. Chamaha pranaha chikure. Vilolapincham chikure because of sandhi anuswara changes to new there. Kapolayoho samullasat kundalam is a compound word. Ardram samullasat kundalam ardram ikshite ardram ikshite. Vilolapincham chikure kapolayoho samullasat कुण्डलमार्द्रमीक्षिते. निधाय धमः प्रणः बाहुं सुहृदं ससीमनि is a compound word. स्थितं धीमः प्रणः भवन्तं भमः प्रणः समलोकयन्त ताः. निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तताः. विलोलपिञ्छञ्चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तताः. तदा च काचित् त्वदुपागमोद्यता गृहीतहस्ता दयितेन यज्वना तदैव संचिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ. तदा च काचित् त्वदुपागमोद्यता is a compound word. गृहीतहस्ता is a compound word. दयितेन यज्वना. तदा च काचित् त्वदुपागमोद्यता गृहीतहस्ता दयितेन यज्वना. तदा एव तदैव because of sandhi sanchintya bhavantam bhamah pranah anjasa bhavantamанjasa विवेश कैवल्यम अहो कैवल्यमहो कृतिनी असौ कृतिन्यसौ because of sandhi. तदैव संचिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ. तदा च काचित् त्वदुपागमोद्यता गृहीतहस्ता दयितेन यज्वना तदैव संचिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ.